अथ श्री सुमध्वविजयः। अथ दशमः सर्गः। सपदि समस्कुरुतभृशं माधव गुणसाधकोऽथ मध्वरविः भृगुकुलतिलकस्थानं तापकरः पापपान्थानां। दशमतिशिष्यः कश्चित् शुभजनतायै कुतूहलनतायै विविधसुवृत्तं वाक्यं काव्यमिव ऊचे स नायकस्तवकम्। भुवनाद्भुतमध्वचेष्टितं न वदेमापि सुरायुषा वयं सकलं खलु किन्तु किञ्चिदप्यथ शुश्रूषुजनाय वर्ण्यते। क्वचिदीश्वरदेवमेष भूपं खननं पान्थजनं विधापयन्तं स्वमपि प्रतिचोदयन्तमूचे क्रियया नो कुशलान् प्रबोधयेति। प्रकारं प्रकटीकर्तुम् आरभ्य विररामनो महीयो मतिमाहात्म्यात् वैवश्येन खनन् खलः। नानेनेनानेनानेनो नूनेन ननु नुन्नाः नानानानो नूनं नानेनानून नानुन्नः। यमशेषभवप्रभवस्परताः मसुकाब्धिरपैतनचित्रमिदं मरुतीदृशी भान्तिः यत्सबने यमशेषभवप्रभवस्परताः। सञ्चरन्नञ्चनीयः कदाचिद्विभुः विष्णुपद्यास्तटं वैष्णवाग्रेसरः प्रापदाप्ते निजैरेषशिष्यैर्व्रतस्त्यक्तविश्वप्लवं शात्रवातङ्कतः। इमान् स्वस्वपूर्वाश्रयानात्मवाक्यात् सलीलब्धयालुः समूलाश्रयात्मा निषेद्रदनादृत्य चानन्यलङ्घ्यां तदात्याययत्तां नदीं संस्मृतिं वा। वारयत वारयत वैरिसुहृदो मून् मारयत मारयत पारगमनात् प्राक् आपतत आलपत इत्यवददुच्चैः सत्वरकराजपुरुषानुचितवाचा। न जडाजले पतत साहसादहो न भयमिवो बहुतया बहोर्जनात् भवतां पतिं क्षितिपतिं दिदृक्षवप्रतियामकेन कलहं चिकीर्षथ। निर्विकारचरितोऽपि परीतः क्रूरकिङ्करसहस्रतयेन सव्रजन्नुदलसज्जगदीशः सिंहराडिव शृगालसमूहे। अप्रकम्प्य वपुषं सुरासुरैः सिंहसंहननमेनमुन्नतं प्राप्तमात्मनगरान्तिकं नृपः प्रेक्षसौधशिखरे स्थितो ब्रवीत्। योऽसौ देवो विश्वदीपप्रदीप्तः कुर्मः सर्वं तत्परानुग्रहेण यामस्तावत्पूर्णमाशामुदीचीम् इत्याद्यं तद्भाषया चित्रवाक्यं। गाम्भीर्यं ऋतुमुर्वीर्यमार्यभावं तेजोग्र्यं गिरमपि देशकालयुक्तां राजास्य स्फुटमुपलभ्य विस्मितोऽस्मै।